श्रीगणपत्यथर्वशीर्ष हरिः ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हरतासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता संधिः सैषा गणेश विद्या गणकऋषिः निश्चित गायत्री छन्दः गणपतिर्देवता ओम गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तमलम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनमदेवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीगणेशकवच मुनिरुवाच ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदम् द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं शिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजाशत्वष्टपल्लवौ जिह्वां पातु गणक्रीडस् चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुरुपौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशा प्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यतस्थानं धूम्रकेतुः सदावतु आमोदस्पग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धेश आग्नेय्यां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौबेर्यां निधिपः पायादेशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत राक्षसासुरवेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च
लज्जां कीर्तिं दयां कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातो गवाश्वं विकटोऽवतु ऊर्जपत्रे लिखित्वेदं यः कंठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवं मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत् फलमाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत् तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वन्द्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः सराजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देवं श्रद्धावते शुभं सर्वरक्षाकरं सर्वमनः कामप्रपूरकम् अनेनास्य कृतारक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानव संभवा श्रीकमला कवचम् ओम अस्याश्चतुरक्षरारि विष्णु वनितायाः कवचस्य श्री भगवान शिवऋषिः अनुष्टुभ छन्दः वाग्भवा देवता वाग्भवं बीजं लज्जाशक्तिः रमाकीलकं कामबीजात्मकं कवचं मम सुवित् पाण्डित्य समृद्धि सिद्धये पाठे विनियोगः ऐङ्कारो मस्तके पातु वाग्भवां सर्वसिद्धिदा ह्रीं पातु चक्षुषोर्मध्ये चक्षुर्युग्मे च शाङ्करी जिह्वायां मुखभृते च कर्णयोर्दन्तयोर्निशि ओष्ठाधारे दन्तपङ्क्तौ तालुमूले हनौ पुनः पातु मां विष्णुवनिता लक्ष्मीः वर्णरूपिणी कर्णयुग्मे भुजद्वन्द्वे स्तनद्वन्द्वे च पार्वती हृदये मणिबन्धे च ग्रीवायां पार्श्वयोर्द्वयोः पृष्ठदेशे च गुह्ये वामे च दक्षिणे तथा उपस्थे च नितम्बे च नाभौ जङ्घाद्वये पुनः जानुचक्रे पदद्वन्द्वे गुटिकेऽङ्गुलीमूलके स्वधातु प्राणशक्त्यां वा सीमन्यां मस्तके तथा सर्वाङ्गे पातु कामेशी महादेवी समुन्नतिः पुष्टिः पातु महामाया उत्कृष्टिः सर्वदावतु रिद्धिः पातु सदा देवी सर्वत्र शम्भुवल्लभा वाग्भवा सर्वदा पातु मां हरगेहिनी रमा पातु महादेवी पातु माया स्वराट् स्वयं सर्वाङ्गे पातु मां लक्ष्मीर् विष्णुमाया सुरेश्वरी विजया पातु भवने जया पातु सदा मम शिवदूती सदा पातु सुन्दरी पातु सर्वदा भैरवी पातु सर्वत्र भैरुण्डा सर्वदावतु परिता पातु मां नित्यमुग्रतारा सदावतु पातु मां कालिका नित्यं कालरात्रि सदावतु नवदुर्गाः सदा पातु कामाख्या सर्वदावतु योगिन्यः सर्वदा पातु मुद्रः पातु सदा सम मात्राः पातु सदा देव्यश्चक्रस्था योगिनीस्गणाः सर्वत्र सर्वकार्येषु सर्वकर्मसु सर्वदा पातु मां देवदेवी च लक्ष्मीः सर्वसमृद्धिदा हरिः ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हरतासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम
गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निश्चित गायत्री छन्दः गणपतिर्देवता ओम गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तमलम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनमदेवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीगणेशकवच मुनिरुवाच ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयोर्वाहनमिमं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं शिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजाशत्कोष्ठपल्लवौ जिह्वां पातु गणक्रीडस् चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्दः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुरुपौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशा प्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यतस्थानं धूम्रकेतुः सदावतु आमोदस्तग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धेश आग्नेय्यां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौबेर्यां निधिपः पायादेशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत राक्षसासुरवेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातो गवाश्वं विकटोऽवतु ऊर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवं मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत फलमाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वन्द्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देवं श्रद्धावते शुभं सर्वरक्षाकरं सर्वमनः कामप्रपूरकम् अनेनास्य कृतारक्ष्या न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानव संभवा श्रीकमला कवचम् ओम अस्याश्चतुरक्षरारि विष्णु वनितायाः कवचस्य श्रीभगवान् शिवऋषिः अनुष्टुभछन्दः वाग्भवा देवता वाग्भवं बीजं लज्जाशक्तिः रमाकीलकं कामबीजात्मकं कवचं मम
पाण्डित्य समृद्धि सिद्धये पाठे विनियोगः। एङ्कारो मस्तके पातु वाग्भवां सर्वसिद्धिदा। ह्रीं पातु चक्षुषोर्मध्ये चक्षुर्युग्मे च शाङ्करी। जिह्वायां मुखव्रते च कर्णयोर्दन्तयोर्निशि। ओष्ठाधारे दन्तपङ्क्तौ तालुमूले हनौ पुनः। पातु मां विष्णुवनिता लक्ष्मीः वर्णरूपिणी। कर्णयुग्मे भुजद्वन्द्वे स्तनद्वन्द्वे च पार्वती। हृदये मणिबन्धे च ग्रीवायां पार्श्वयोर्द्वयोः। पृष्ठदेशे च गुह्ये वामे च दक्षिणे तथा। उपस्थे च नितम्बे च नाभौ जङ्घाद्वये पुनः। जानुचक्रे पदद्वन्द्वे गुटिकेऽङ्गुलीमूलके। स्वधातु प्राणशक्त्यां वा सीमन्यां मस्तके तथा। सर्वाङ्गे पातु कामेशी महादेवी समुन्नतिः। पुष्टिः पातु महामाया उत्कृष्टिः सर्वदावतु। रिद्धिः पातु सदा देवी सर्वत्र शम्भुवल्लभा। वाग्भवा सर्वदा पातु मां हरगेहिनी। रमा पातु महादेवी पातु माया स्वराट् स्वयं। सर्वाङ्गे पातु मां लक्ष्मीर् विष्णुमाया सुरेश्वरी। विजया पातु भवने जया पातु सदा मम। शिवदूती सदा पातु सुन्दरी पातु सर्वदा। भैरवी पातु सर्वत्र भैरुण्डा सर्वदावतु। त्वरिता पातु मां नित्यमुग्रतारा सदावतु। पातु मां कालिका नित्यं कालरात्रि सदावतु। नवदुर्गाः सदा पातु कामाख्या सर्वदावतु। योगिन्यः सर्वदा पातु मुद्रः पातु सदा सम। मात्राः पातु सदा देव्यश्चक्रस्था योगिनीस्गणाः। सर्वत्र सर्वकार्येषु सर्वकर्मसु सर्वदा। पातु मां देवदेवी च लक्ष्मीः सर्वसमृद्धिदा। हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हरतासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात्। सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वमवस्थात्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम्। एतत्तौमनुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम्। नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चितगायत्री छन्दः। गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं। रक्तमलम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं। भक्तानुकम्पिनमदेवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये। नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीगणेशकवच। मुनिरुवाच ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे। त्रेतायां तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदम्। द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं। तुर्ये तु द्विभुजं शिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु
परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजाशत्कोष्ठपल्लवौ जिह्वां पातु गणक्रीडस् चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्दः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुरुपौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशा प्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यतस्थानं धूम्रकेतुः सदावतु आमोदस्पग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धेश आग्नेय्यां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौबेर्यां निधिपः पायादेशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत राक्षसासुरवेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातो गवाश्वं विकटोऽवतु ऊर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवं मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत फलमाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वन्द्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः सराजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देवं श्रद्धावते शुभं सर्वरक्षाकरं सर्वमनः कामप्रपूरकम् अनेनास्य कृतारक्ष्या न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानव संभवा श्रीकमला कवचम् ओम अस्याश्चतुरक्षरारि विष्णु वनितायाः कवचस्य श्रीभगवान् शिवऋषिः अनुष्टुभ छन्दः वाग्भवा देवता वाग्भवं बीजं लज्जाशक्तिः रमाकीलकं कामबीजात्मकं कवचं मम सुवित्पाण्डित्य समृद्धिसिद्धये पाठे विनियोगः ऐङ्कारो मस्तके पातु वाग्भवां सर्वसिद्धिदा ह्रीं पातु चक्षुषोर्मध्ये चक्षुर्युग्मे च शाङ्करी जिह्वायां मुखभृते च कर्णयोर्दन्तयोर्निशि ओष्ठाधारे दन्तपङ्क्तौ तालुमूले हनौ पुनः पातु मां विष्णुवनिता लक्ष्मीः वर्णरूपिणी कर्णयुग्मे भुजद्वन्द्वे स्तनद्वन्द्वे च पार्वती हृदये मणिबन्धे च ग्रीवायां पार्श्वयोर्द्वयोः पृष्ठदेशे च गुह्ये वामे च दक्षिणे तथा उपस्थे च नितम्बे च नाभौ जङ्घाद्वये पुनः जानुचक्रे पदद्वन्द्वे गुटिकेऽङ्गुलिमूलके स्वधातु प्राणशक्त्यां वा सीमन्यां मस्तके तथा सर्वाङ्गे पातु कामेशी महादेवी समुन्नतिः पुष्टिः पातु महामाया उत्कृष्टिः सर्वदावतु रिद्धिः पातु सदा देवी सर्वत्र शम्भुवल्लभा वाग्भवा सर्वदा पातु मां हरगेहिनी रमा पातु महादेवी पातु माया स्वराट् स्वयं सर्वाङ्गे पातु मां लक्ष्मीर् विष्णुमाया सुरेश्वरी विजया पातु भवने जया पातु सदा मम शिवदूती सदा पातु सुन्दरी पातु सर्वदा भैरवी पातु सर्वत्र भैरुण्डा सर्वदावतु परिता पातु मां नित्यमुग्रतारा सदावतु पातु मां कालिका नित्यं कालरात्रि सदावतु नवदुर्गाः सदा पातु कामाख्या सर्वदावतु योगिन्यः सर्वदा पातु मुद्रः पातु सदा सम मात्राः पातु सदा देव्यश्चक्रस्था योगिनीः गणाः सर्वत्र सर्वकार्येषु सर्वकर्मसु सर्वदा
पातु मां देवदेवी च लक्ष्मीः सर्वसमृद्धिदा। हरिः ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हरतासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वमवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौमनुस्वरूपम्। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपम्, बिन्दुरुत्तररूपम्, नादः सन्धानम्, संहिता सन्धिः। सैषा गणेश विद्या गणकऋषिः निश्चित गायत्री छन्दः गणपतिर्देवता। ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तमलम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनमदेवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये। नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीगणेशकवच मुनिरुवाच ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयोर्वाहनमिमं षड्बाहुकं सिद्धिदं। द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं शिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः। नयने भालचन्द्रस्तु गजाशत्वष्टपल्लवौ जिह्वां पातु गणक्रीडस् चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः। श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्दः स्तनौ विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बोजठरं महान्। धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गणक्रीडो जानुजङ्घे ऊरो मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुरुपौ सदावतु। क्षिप्रप्रसादनो बाहु पाणि आशा प्रपूरकः। अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः। सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु। अनुक्तमपि यतस्थानं धूम्रकेतुः सदावतु। आमोदस्तग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धेश आग्नेय्यां सिद्धिदायकः। दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः। कौबेर्यां निधिपः पायादेशान्यामीशनन्दनः। दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत। राक्षसासुरवेताल ग्रहभूत पिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं। ज्ञानं धर्मं च लक्ष्मीं च
लज्जां कीर्तिं दयां कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातो गवाश्वं विकटोऽवतु ऊर्जपत्रे लिखित्वेदं यः कंठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवं मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत फलमाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वन्द्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देवं श्रद्धावते शुभं सर्वरक्षाकरं सर्वमनः कामप्रपूरकम् अनेनास्य कृतारक्ष्या न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानव संभवा श्रीकमला कवचम् ओम अस्याश्चतुरक्षरारि विष्णु वनितायाः कवचस्य श्रीभगवान् शिवऋषिः अनुष्टुभ छन्दः वाग्भवा देवता वाग्भवं बीजं लज्जाशक्तिः रमाकीलकं कामबीजात्मकं कवचं मम सुवित् पाण्डित्य समृद्धि सिद्धये पाठे विनियोगः ऐङ्कारो मस्तके पातु वाग्भवां सर्वसिद्धिदा ह्रीं पातु चक्षुषोर्मध्ये चक्षुर्युग्मे च शाङ्करी जिह्वायां मुखभृते च कर्णयोर्दन्तयोर्निशि ओष्ठाधारे दन्तपङ्क्तौ तालुमूले हनौ पुनः पातु मां विष्णुवनिता लक्ष्मीः वर्णरूपिणी कर्णयुग्मे भुजद्वन्द्वे स्तनद्वन्द्वे च पार्वती हृदये मणिबन्धे च ग्रीवायां पार्श्वयोर्द्वयोः पृष्ठदेशे च गुह्ये वामे च दक्षिणे तथा उपस्थे च नितम्बे च नाभौ जङ्घाद्वये पुनः जानुचक्रे पदद्वन्द्वे गुटिकेऽङ्गुलीमूलके स्वधातु प्राणशक्त्यां वा सीमन्यां मस्तके तथा सर्वाङ्गे पातु कामेशी महादेवी समुन्नतिः पुष्टिः पातु महामाया उत्कृष्टिः सर्वदावतु रिद्धि पातु सदा देवी सर्वत्र शम्भुवल्लभा वाग्भवा सर्वदा पातु मां हरगेहिनी रमा पातु महादेवी पातु माया स्वराट् स्वयं सर्वाङ्गे पातु मां लक्ष्मीर् विष्णुमाया सुरेश्वरी विजया पातु भवने जया पातु सदा मम शिवदूती सदा पातु सुन्दरी पातु सर्वदा भैरवी पातु सर्वत्र भैरुण्डा सर्वदावतु त्वरिता पातु मां नित्यमुग्रतारा सदावतु पातु मां कालिका नित्यं कालरात्रि सदावतु नवदुर्गाः सदा पातु कामाख्या सर्वदावतु योगिन्यः सर्वदा पातु मुद्रः पातु सदा सम मात्राः पातु सदा देव्यश्चक्रस्था योगिनीस्गणाः सर्वत्र सर्वकार्येषु सर्वकर्मसु सर्वदा पातु मां देवदेवी च लक्ष्मीः सर्वसमृद्धिदा हरिः ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हरतासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम
गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता संधिः सैषा गणेश विद्या गणकऋषिः निश्चित गायत्री छन्दः गणपतिर्देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तमलम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनमदेवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीगणेशकवचं मुनिरुवाच ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयोर्वाहनमिमं षड्बाहुकं सिद्धिदम् द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं शिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजाशत्वष्टपल्लवौ जिह्वां पातु गणक्रीडस् चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्दः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुरुपौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशा प्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यतस्थानं धूम्रकेतुः सदावतु आमोदस्तग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धेश आग्नेय्यां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौबेर्यां निधिपः पायादेशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत राक्षसासुरवेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातो गवाश्वं विकटोऽवतु ऊर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवं मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत फलमाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वन्द्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देवं श्रद्धावते शुभं सर्वरक्षाकरं सर्वमनः कामप्रपूरकम् अनेनास्य कृतारक्ष्या न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानव संभवा। श्रीकमलाकवचम् ओम अस्याश्चतुरक्षरारि विष्णु वनितायाः कवचस्य श्रीभगवान् शिवऋषिः अनुष्टुभछन्दः वाग्भवा देवता वाग्भवं बीजं लज्जाशक्तिः रमाकीलकं कामबीजात्मकं कवचं मम सुवित्
पाण्डित्य समृद्धि सिद्धये पाठे विनियोगः। ऐङ्कारो मस्तके पातु वाग्भवां सर्वसिद्धिदा। ह्रीं पातु चक्षुषोर्मध्ये चक्षुर्युग्मे च शाङ्करी। जिह्वायां मुखव्रते च कर्णयोर्दन्तयोर्निशि। ओष्ठाधारे दन्तपङ्क्तौ तालुमूले हनौ पुनः। पातु मां विष्णुवनिता लक्ष्मीः वर्णरूपिणी। कर्णयुग्मे भुजद्वन्द्वे स्तनद्वन्द्वे च पार्वती। हृदये मणिबन्धे च ग्रीवायां पार्श्वयोर्द्वयोः। पृष्ठदेशे च गुह्ये वामे च दक्षिणे तथा। उपस्थे च नितम्बे च नाभौ जङ्घाद्वये पुनः। जानुचक्रे पदद्वन्द्वे गुटिकेऽङ्गुलीमूलके। स्वधातु प्राणशक्त्यां वा सीमन्यां मस्तके तथा। सर्वाङ्गे पातु कामेशी महादेवी समुन्नतिः। पुष्टिः पातु महामाया उत्कृष्टिः सर्वदावतु। रिद्धिः पातु सदा देवी सर्वत्र शम्भुवल्लभा। वाग्भवा सर्वदा पातु मां हरगेहिनी। रमा पातु महादेवी पातु माया स्वराट् स्वयं। सर्वाङ्गे पातु मां लक्ष्मीर् विष्णुमाया सुरेश्वरी। विजया पातु भवने जया पातु सदा मम। शिवदूती सदा पातु सुन्दरी पातु सर्वदा। भैरवी पातु सर्वत्र भैरुण्डा सर्वदावतु। त्वरिता पातु मां नित्यमुग्रतारा सदावतु। पातु मां कालिका नित्यं कालरात्रि सदावतु। नवदुर्गाः सदा पातु कामाख्या सर्वदावतु। योगिन्यः सर्वदा पातु मुद्रः पातु सदा सम। मात्राः पातु सदा देव्यश्चक्रस्था योगिनीस्गणाः। सर्वत्र सर्वकार्येषु सर्वकर्मसु सर्वदा। पातु मां देवदेवी च लक्ष्मीः सर्वसमृद्धिदा। हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हरतासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात्। सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वमवस्थात्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम्। एतत्तौमनुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः। सैषा गणेश विद्या गणकऋषिः निश्चित गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं। रक्तमलम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं। भक्तानुकम्पिनमदेवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये। नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीगणेशकवच मुनिरुवाच ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे। त्रेतायां तु मयूर्वाहनमिमं षड्बाहुकं सिद्धिदं। द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं। तुर्ये तु द्विभुजं शिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु
परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजाशत्कोष्ठपल्लवौ जिह्वां पातु गणक्रीडस् चिबुकं गिरिजासुतः वाचमु विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्दः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुरुपौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यतस्थानं धूम्रकेतुः सदावतु आमोदस्तग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धेश आग्नेय्यां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौबेर्यां निधिपः पायादेशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत राक्षसासुरवेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातो गवाश्वं विकटोऽवतु ऊर्जपत्रे लिखित्वेदं यः कंठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवं मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत फलमाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वन्द्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेश कवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देवं श्रद्धावते शुभं सर्वरक्षाकरं सर्वमनः कामप्रपूरकम् अनेनास्य कृतारक्ष्या न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानव संभवा श्रीकमला कवचम् ओम अस्याश्चतुरक्षरारि विष्णु वनितायाः कवचस्य श्रीभगवान् शिवऋषिः अनुष्टुभछन्दः वाग्भवा देवता वाग्भवं बीजं लज्जाशक्तिः रमाकीलकं कामबीजात्मकं कवचं मम सुवित्पाण्डित्य समृद्धिसिद्धये पाठे विनियोगः ऐङ्कारो मस्तके पातु वाग्भवां सर्वसिद्धिदा ह्रीं पातु चक्षुषोर्मध्ये चक्षुर्युग्मे च शाङ्करी जिह्वायां मुखभृते च कर्णयोर्दन्तर्योर्निशि ओष्ठाधारे दन्तपङ्क्तौ तालुमूले हनौ पुनः पातु मां विष्णुवनिता लक्ष्मीः वर्णरूपिणी कर्णयुग्मे भुजद्वन्द्वे स्तनद्वन्द्वे च पार्वती हृदये मणिबन्धे च ग्रीवायां पार्श्वयोर्द्वयोः पृष्ठदेशे च गुह्ये वामे च दक्षिणे तथा उपस्थे च नितम्बे च नाभौ जङ्घाद्वये पुनः जानुचक्रे पदद्वन्द्वे गुटिकेऽङ्गुलीमूलके स्वधातु प्राणशक्त्यां वा सीमन्यां मस्तके तथा सर्वाङ्गे पातु कामेशी महादेवी समुन्नतिः पुष्टिः पातु महामाया उत्कृष्टिः सर्वदावतु रिद्धिः पातु सदा देवी सर्वत्र शम्भुवल्लभा वाग्भवा सर्वदा पातु मां हरगेहिनी रमा पातु महादेवी पातु माया स्वराट् स्वयं सर्वाङ्गे पातु मां लक्ष्मीर् विष्णुमाया सुरेश्वरी विजया पातु भवने जया पातु सदा मम शिवदूती सदा पातु सुन्दरी पातु सर्वदा भैरवी पातु सर्वत्र भैरुण्डा सर्वदावतु त्वरिता पातु मां नित्यमुग्रतारा सदावतु पातु मां कालिका नित्यं कालरात्रि सदावतु नवदुर्गाः सदा पातु कामाख्या सर्वदावतु योगिन्यः सर्वदा पातु मुद्रः पातु सदा सम मात्राः पातु सदा देव्यश्चक्रस्था योगिनीस्गणाः सर्वत्र सर्वकार्येषु सर्वकर्मसु सर्वदा पातु मां देवदेवी च लक्ष्मीः सर्वसमृद्धिदा।
हरिः ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हरतासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता संधिः सैषा गणेशविद्या गणकऋषिः निश्चितगायत्री छन्दः गणपतिर्देवता ओम गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तमलम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनमदेवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीगणेशकवच मुनिरुवाच ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तुमयोर्वाहनमिमं षड्बाहुकं सिद्धिदम् द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं शिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजाशत्वष्टपल्लवौ जिह्वां पातु गणक्रीडस् चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुरुपौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशा प्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यतस्थानं धूम्रकेतुः सदावतु आमोदस्तग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धेश आग्नेय्यां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौबेर्यां निधिपः पायादेशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत राक्षसासुरवेतालग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुर्धनं च धान्यं च
गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातो गवाश्वं विकटोऽवतु ऊर्जपत्रे लिखित्वेदं यः कंठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्ष पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवं मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत फलमाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत् तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वन्द्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः सराजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेश कवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देवं श्रद्धावते शुभं सर्वरक्षाकरं सर्वमनः कामप्रपूरकम् अनेनास्य कृतारक्ष्या न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानव संभवा श्रीकमला कवचम् ओम अस्याश्चतुरक्षरारि विष्णु वनितायाः कवचस्य श्री भगवान शिवऋषिः अनुष्टुभ छन्दः वाग्भवा देवता वाग्भवं बीजं लज्जाशक्तिः रमाकीलकं कामबीजात्मकं कवचं मम सुवित् पाण्डित्य समृद्धि सिद्धये पाठे विनियोगः ऐङ्कारो मस्तके पातु वाग्भवां सर्वसिद्धिदा ह्रीं पातु चक्षुषोर्मध्ये चक्षुर्युग्मे च शाङ्करी जिह्वायां मुखभृते च कर्णयोर्दन्तर्योर्निशि ओष्ठाधारे दन्तपङ्क्तौ तालुमूले हनौ पुनः पातु मां विष्णुवनिता लक्ष्मीः वर्णरूपिणी कर्णयुग्मे भुजद्वन्द्वे स्तनद्वन्द्वे च पार्वती हृदये मणिबन्धे च ग्रीवायां पार्श्वयोर्द्वयोः पृष्ठदेशे च गुह्ये वामे च दक्षिणे तथा उपस्थे च नितम्बे च नाभौ जङ्घाद्वये पुनः जानुचक्रे पदद्वन्द्वे गुटिकेऽङ्गुलिमूलके स्वधातु प्राणशक्त्यां वा सीमन्यां मस्तके तथा सर्वाङ्गे पातु कामेशी महादेवी समुन्नतिः पुष्टिः पातु महामाया उत्कृष्टिः सर्वदावतु रिद्धिः पातु सदा देवी सर्वत्र शम्भुवल्लभा वाग्भवा सर्वदा पातु मां हरगेहिनी रमा पातु महादेवी पातु माया स्वराट् स्वयं सर्वाङ्गे पातु मां लक्ष्मीर् विष्णुमाया सुरेश्वरी विजया पातु भवने जया पातु सदा मम शिवदूती सदा पातु सुन्दरी पातु सर्वदा भैरवी पातु सर्वत्र भैरुण्डा सर्वदावतु परिता पातु मां नित्यमुग्रतारा सदावतु पातु मां कालिका नित्यं कालरात्रि सदावतु नवदुर्गाः सदा पातु कामाख्या सर्वदावतु योगिन्यः सर्वदा पातु मुद्रः पातु सदा सम मात्राः पातु सदा देव्यश्चक्रस्था योगिनीस्गणाः सर्वत्र सर्वकार्येषु सर्वकर्मसु सर्वदा पातु मां देवदेवी च लक्ष्मीः सर्वसमृद्धिदा।